व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभुः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि सहृदयाः सज्जनाः जिज्ञासवः छात्राः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने अयं विचारः सञ्जातः यत् अर्थवन्तो वर्णाः अनर्थका वा एतस्मिन् विषये वर्णानाम् अर्थवत्वं पक्षमादायपि भगवता भाष्यकारेण समाहितम् अनर्थकत्वपक्षमपि आदाय समाहितम्। अनन्तरं प्रश्नः भवति अत्र किमत्र न्याय्यम्, अर्थात् वर्णः अर्थवन्तः इति स्वीकरणीयम् अनर्थका वा इति स्वीकरणीयम् इत्यस्मिन् विषये भगवान् भाष्यकारः कथयति उभयम् इत्याह। कथम् उभयं भवितुमर्हति तद्विषयेपि समाहितं। तद्विषये कथितं स्वाभाविकमेतत्, एतत् स्वाभाविकं वर्तते। स्वाभाविकम् इत्यस्य किं तात्पर्यम्, अर्थात् स्वाभाविक शक्तिमत्वात् तादृशी यस्य यादृशी शक्ति वर्तते तत्र एकस्मिन् वर्णे अर्थवत्ता वर्तते, तत्र तस्य एकस्य वर्णस्य कस्मिंश्चित् अर्थे शक्तिः वर्तते, तो तस्मात् तथा बोधः भवति चेत् वर्णसमूहस्य संघातस्य यत्र शक्तिर्वर्तते यस्मिन् अर्थे तेन तस्य अर्थस्य प्राप्तिः भवति। तात्पर्यम् इत्थं वर्तते तत्र स्वाभाविकतया यस्मिन् अर्थे केवलं वर्णमात्रस्य वर्णसमूहस्य वा शक्तिः वर्तते तेन तथार्थलाभः भवति। यत्र वर्णसमूहस्य शक्तिः अर्थविशेषे वर्तते तद्घटकाः ये वर्णाः ते अनर्थकाः वर्तन्ते, किन्तु यस्य वर्णस्य तस्मिन् अर्थविशेषे शक्तिः वर्तते तर्हि सः वर्णः सार्थकः अर्थवान् भवति इति भगवतः भाष्यकारस्य तात्पर्यम्। पुनः तत्र अत्र विचारः भवति यतोहि यः विषयः पूर्वं प्रतिपादितः अर्थवन्तो वर्णाः एतस्मिन् विषये तत्र कथितवन्तः भगवान् भाष्यकारः कथं य एष भवतः वर्णानाम् अर्थवत्तायां हेतुपतिष्ठा अर्थवन्तो वर्णाः धातु प्रातिपदिक प्रत्ययनिपातानाम् एकवर्णानाम् अर्थदर्शनात् वर्णव्यत्यये चार्थान्तर गमनात् वर्णानुपलब्धचानर्थकते संघातार्थवत्वाच्च। यतोहि अर्थवन्तो वर्णाः इति विषये एतानि त्रीणि तत्र त्रीणि वार्तिकानि त्रीणि किं चत्वारि वार्तिकानि तत्र उपस्थापितानि। प्रथमं वार्तिकं भवति अर्थवन्तो वर्णाः धातु प्रातिपदिक प्रत्ययनिपातानाम् एकवर्णानाम् अर्थदर्शनात्। द्वितीयं वार्तिकं भवति वर्णव्यत्यये चार्थान्तरगमनात्। तृतीयं वार्तिकं भवति वर्णानुपलब्धौ चानर्थकतेः। चतुर्थं वार्तिकं भवति संघातार्थवत्वाच्च। अर्थात् एते तत्र एतानि यानि वार्तिकानि तत्र कथितानि सन्ति, कथं कथितानि सन्ति, किमर्थं कथितानि, यतोहि संघान्तराणि एव एतानि एवं जातीयकानि अर्थान्तरेषु वर्तन्ते। अर्थात्
एतैः वार्तिकैः यद् वर्णानाम् अर्थवत्वं साध्यते तत् समीचीनं नास्ति। तेषां तादृशः समुदायः एव अर्थवान् वर्तते, एवमेव स्वीकरणीयम्। यथा कूप इति समुदायः कूपार्थं कथयति, सूप इति समुदायः सूपार्थं कथयति, यूप इति समुदायः यूपार्थं कथयति। भवान् तस्मिन् समये किं कथितवान्? यदि हि वर्णवृत्त्यै कृतम् अर्थान्तरगमनं स्यात् भूयिष्ठः कूपार्थः सूपे स्यात्। यतो हि तत्र लिखितं तत्र कूपः यूपः सूपः इत्यत्र सककारेण तत्र कूपार्थः गम्यते, ककारं विना तदर्थः न गम्यते। एवं सकारेण सूपार्थः गम्यते, तं विना तादृशार्थः न गम्यते। एवं यूपै सयकारेण यूपार्थः गम्यते, तद्रहितेन न गम्यते। अतः अर्थवन्तो वर्ण इति भवता प्रतिपादितं तत्र। अत्र भाष्यकारः तम एव पूर्वं दत्तं तर्कम् उपस्थाय तस्य खण्डनं विदधाति। अत्र विचारयति यदि वर्णवृत्त्यै कृतम् अर्थान्तरगमनं स्यात् भूयिष्ठः कूपार्थः सूपे स्यात्। यतो हि ककारम् अपहाय तत्र ऊप इति यः समुदायः सः सूपेपि तथैव वर्तते। अतः अधिकस्य अर्थस्य प्रतीतिः तत्र सूपेपि कूपार्थस्य स्यात्। अतएव कथयति भूयिष्ठः कूपार्थः सूपे स्यात्, सूपार्थस्य कूपे स्यात्, कूपार्थस्य यूपे स्यात्, यूपार्थस्य कूपे स्यात्, यूपार्थस्य सूपे स्यात्। यतस्तु न खलु किंचित सूपस्य वा यूपे, यूपस्य वा कूपे, कूपस्य वा यूपे, यूपस्य वा सूपे, अतो मन्यामहे संघान्तराणि एवं संघान्तराणि एवं जातीयकानि अर्थान्तरेषु वर्तन्ते इति। तात्पर्यं किम्? अर्थात वर्णे वृत्त्यकरम् अर्थान्तरं तत्र न गच्छति, अपितु समुदायः एव अर्थवान् भवति। अतएव अत्र उच्यते यदि वर्णवृत्त्यै कृतम् अर्थान्तरगमनं स्यात् भूयाष्ठः कूपार्थः सूपे स्यात्। एतत्र स्वरूपं वर्णानाम् अधिकं वर्तते। ककारं विनैव सूपे, तत्र सकारं विना तत्र कूप इत्यत्र कूपार्थः अधिकः स्यात्। एवं सूपार्थस्य कूपे स्यात्, कूपार्थस्य यूपे स्यात्, यूपार्थस्य कूपे स्यात्, एवं यूपार्थस्य सूपे स्यात्। यतस्तु खलु न किंचित सूपस्य वा यूपे, सूपस्य तत्र किंचित यूपे नास्ति, एवं यूपे यूपस्य कूपे नास्ति, कूपस्य यूपे नास्ति, यूपस्य च सूपे नास्ति। अनेन किं ज्ञायते? यतो हि यूप इत्युच्चारणेन सूपार्थस्य किंचिदपि प्रतीतिर्न भवति, यूपे च कूपार्थस्य प्रतीतिर्न भवति, कूपे च यूपार्थस्य अथ च सूपे यूपार्थस्य प्रतीतिर्न भवति। अनेन ज्ञायते यः समुदायः स एव अर्थवान् वर्तते। संघान्तराणि एवं जातीयकानि अर्थान्तरेषु वर्तन्ते इत्यनेन ज्ञायते। एवमपि प्रतीयते यत् वस्तुतः यथा पूर्वमुक्तं यस्य यत्र शक्तिः तेन पदेन तस्य अर्थस्य ग्रहणं भवति। एक वर्णात्मकं यत् पदं तस्मात् अर्थावगति भवति इति कृत्वा सर्वे वर्णाः भिन्न भिन्नतया सार्थका इति वक्तुं शक्यते। यस्य यत्र शक्तिः तेन तदर्थस्य प्रतीतिः। इण धातोः इक स्मरणे धातोः इंग अध्ययने धातोः तत्र तस्य अर्थ तस्मिन् अर्थ विशेषे शक्तिः वर्तते। अतः एक वर्णात्मकेन धातुना तस्य अर्थ विशेषस्य संप्राप्तिः जायते। एवं प्रातिपदिकेनापि प्रत्ययेनापि तैः सर्वैरपि अर्थविशेषस्य एक वर्णात्मकैः
तत्तत् अर्थविशेषस्य प्रतीति जातीति कृत्वा सर्वेपि वर्णाः अर्थवन्तः सन्ति इति वक्तुं शक्यते। एवं यस्य समुदायस्य यत्र शक्तिः वर्तते तत्र समुदायः ये अर्थवान् भवति, तस्य यः अवयवः सः अर्थवान् न भवति। एवं रूपेण भाष्यकारेण साधितम्। एवं वर्णानाम् अर्थवत्तायां यत् कथितं तो साधि अनर्थकत्वं द्योतितम्, अतः अनर्थकत्वं द्योतितं भवति। यतो हि यो हि यः कूपे कूपार्थः स ककारस्य, यः सूपे सूपार्थः स सकारस्य, यः यूपे यूपार्थः स यकारस्य इत्युच्यते, तर्हि तद् घटकः यः ऊप इति शब्दः वर्तते तस्य तु कश्चन अर्थः एव न स्यात्, स तु अनर्थकः एव स्यात्। अनेन ज्ञायते एवं नास्ति। केवलं ककारः एव अर्थवान्, अतएव ककारस्य तत्र सम्मेलने कूप शब्दार्थवान् भवति, यकारेण यूप शब्दार्थवान् भवति, सकारेण सूप शब्दार्थवान् भवति। तर्हि यूप शब्दः ऊप शब्दः या वर्तते, अकारोत्तर उकारोत्तर पकारोत्तर अकारत्व रूपः, स तु अनर्थकः स्यात्, तस्य कश्चन अर्थः एव न वर्तते। किन्तु सः अनर्थकः नास्ति, यतो हि तत्र समुदायः एव अर्थवान् वर्तते। कूप इति समुदायः अर्थवान्, यूप इति समुदायः अर्थवान्, सूप इति समुदायः अर्थवान् वर्तते। तत्र ककारः अर्थवान्, सककारेण यूप इत्यनेन तत्र तादृशः अर्थः भवति इति तत्र ककारस्य यूपार्थः एवं नास्ति। अत एव प्रदीपकारोऽपि तथा तत्र एकं पद्यं प्रस्तौति, न कूपयूपसूपानामन्वयोऽर्थस्य विद्यते ततोऽर्थान्तरवाचित्वं संघातस्यैव गम्यते। अत्र कूपयूपसूपानाम् अन्वयः तत्र एकेन वर्णेन तस्य अर्थस्य विषये न वर्तते, अपितु एते कूपयूप शब्दाः यत् अर्थ भिन्नस्य अर्थस्य वाचकः भवन्ति तत्तेषां संघातः एव अर्थवाचकः भवति। तत्र केवलं ककारः, केवलं यकारः, केवलं सकारः तत्र अर्थवाचकाः न भवन्ति इति वक्तुं शक्यते। अतएव सर्वं विचार्य अनन्तरम् एतत् कथितं तत्रेदम् अपरिहृतं भवति संघातार्थवत्वाच्च। अतः यानि तत्र ये हेतवः पूर्वं दत्ताः वर्तन्ते, अर्थवन्तो वर्णाः धातु प्रातिपदिक प्रत्यय निपातानाम् एकवर्णानाम् अर्थदर्शनात् वर्णविधे चार्थान्तरगमनात् वर्णारुद्धौ चानर्थगते इति त्रीणि यानि वार्तिकानि तानि अत्र निराकृतानि। केवलम् एकं वार्तिकं संघातार्थवत्वाच्च एतद्वार्तिकं तत्र सिद्धान्तं भवति इति कृत्वा एतत् अपरिहृतं संघातार्थवत्वाच्च इति तत्र कथितवान्। एतस्याः प्रातिपदिकसंज्ञां परिहारं वक्ष्यामि, किन्तु एतस्यापि तत्र विचारः वर्तते प्रातिपदिकसंज्ञा विषये, तत्र अपरोपि तत्र विचारः भविष्यति यत्र तस्य परिहारोऽपि स्यात्। तो इत्थम् अत्र विचारः विहितः। अधुना प्रत्याहारे अनुबन्धानां ग्रहणं भवति न वा, भवति चेत् कथं भवति, अथवा तत्र अनुबन्धानां तत्र ग्रहणस्य स्वीकारे कः लाभः का च हानिः इत्यस्मिन् विषयेपि कश्चन विचारः भगवान् भाष्यकारः प्रस्तौति। तत्र अयुण् ऋलृक् ए ओम् इति चत्वारि सूत्राणि आदाय एव अयं विषयः प्रवर्तते इति भाष्यकारः सूचयति। प्रत्याहारेनुबन्धानां कथमधिग्रहणेषु न, तत्र श्लोकवार्तिकं वर्तते यस्य संपूर्णं स्वरूपं प्रत्याहारेनुबन्धानां कथम् अधिग्रहणेषु न आचारादप्रधानत्वात् लोपश्च बलवत्ता इति संपूर्णं वार्तिकं श्लोकवार्तिकं वर्तते।
अत्र तत् पृथक पृथक्तया एतस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। य एते अक्षु प्रत्याहारार्थाः अनुबन्धाः क्रियन्ते एतेषाम् अग्रहेण ग्रहणं कस्मान् न भवति इति प्रश्नः। अक्षु अक्षु नाम तत्र अयादि प्रत्याहारेषु अण प्रत्याहारः, अक प्रत्याहारः, एंग प्रत्याहारः, अच प्रत्याहारः, इच प्रत्याहारः, एते प्रत्याहारः तत्र अच प्रत्याहार मध्ये तत्र एते प्रत्याहारः तत्र भवन्ति। तत्र अनुबन्धानां ग्रहणं कथं न भवति इति प्रश्नः। तत्रापि एतेषाम् अजग्रहणेन ग्रहणं कस्मान् न भवति। यद्यत्र अणग्रहणेन इत्यापि वक्तुं शक्यते, इकग्रहणेन, इचग्रहणेन, एवमपि अकग्रहणेन अत्रापि तादृशी शंका भवेत्। किन्तु अत्र भगवान् भाष्यकारः अजग्रहणेन कस्मान् ग्रहणं न तत्र यतो हि अच कार्याणि तत्र विशेषरूपेण कथितानि सन्ति। यतो हि अज निमित्तकं यत् कार्यं तत् अधिकं वर्तते इति कृत्वा अत्र अच इत्यस्य उपादानं विहितं भगवता भाष्यकारेण। अन्यथा कस्यापि एकस्य प्रत्याहारस्य तत्र चर्चां कुर्यात्। यतो हि ततः पूर्वं तत्र अण प्रत्याहारः भवति, अक प्रत्याहारः भवति, इक प्रत्याहारः भवति, अनन्तरं तत्र इच प्रत्याहारोऽपि वर्तते। एतेषां समेषां प्रत्याहाराणां चर्चां विहाय केवलम् अच प्रत्याहारस्य चर्चा कृता, येषाम् अधिग्रहणे ग्रहणं कस्मान् न भवति इत्यस्य मुख्यं तात्पर्यम् एतदेव यत् अनिमित्तकानि कार्याणि अधिकानि सन्ति इति कृत्वा तस्य ग्रहणम् अत्र विहितं वर्तते। अथ च तत्र तस्य व्यापकत्वात् तदपेक्षया अजपेक्षया तत्र इचादीनाम् अक अण अच अण अक इचादीनां तत्र व्याप्यत्वं वर्तते, तस्य व्यापकत्वं वर्तते। तो व्यापक क्षेत्रे व्याप्य क्षेत्राणां स्वतः एव ग्रहणं भवति इति कृत्वापि तत्र अत्र अच प्रत्याहारस्य ग्रहणं कृतं भगवता भाष्यकारेण। पुनः प्रश्नः भवति किञ्च स्यात् दधिणकारीयति मधुणकारीयति इको यणचि इति यणादेशः प्रसज्येते। अत्र इक अच प्रत्याहार मध्ये नकारस्य ग्रहणं भवेत्। यदा अनुबन्धानां तत्र प्रत्याहारे ग्रहणं भवति तर्हि नकारस्य अणुघटकस्य नकारस्य अच प्रत्याहारे प्रवेशः स्यात्। तस्मिन् नकारे अचि परे दधिणकारे यदि मधुणकारे इत्यत्र इकोणि सूत्रेण अत्र यण् कार्यं स्यात्, तन्न भवेत् इति कृत्वा अनुबन्धानाम् अधिग्रहणेषु ग्रहणं न भवति इति तत्र तात्पर्यम्। अत्र अपरोपि हेतु आचारात् तत्र प्रश्नः भवति यदा एकः एव हेतुः वर्तते तेनैव तस्य शान्तिर्जाता, तर्हि अपरस्य हेतोः कथनस्य का आवश्यकता इत्यपि वक्तुं शक्यते। कश्चन तत्र विचारः भवितुमर्हति। यतो हि अजग्रहणेन ग्रहणं न स्यात् इति कृत्वा अनुबन्धानां तत्र प्रत्याहारे ग्रहणं न भवति इति रूपेण तत्र समाहितं। तत्र दोषाः अपि दत्ताः वर्तन्ते, तेषां समाधानाय तादृशं कार्यं विहितम् इति वक्तुं शक्यते। अनेनैव पूर्वस्याः जिज्ञासायाः शान्तत्वात् पुनः अत्र आचारात् इति कथनस्य का आवश्यकता। तदा उच्यते तत्र पूर्वं प्रश्नः प्रत्याहारे अनुबन्धानां ग्रहणाभावः। अत्र प्रत्याहारे अनुबन्धानां ग्रहणं न भवति। तो अनुबन्धाः अत्र पक्षः, प्रत्याहारबोध विषयत्वाभावः कत्र साध्यम्। आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः एते हेतवः सन्ति, अतएव एतेषां पृथक्तया उपादानं वर्तते।
तो पूर्वं प्रथमः हेतुः भवति आचारात्। अनुबन्धाः प्रत्याहारजन्यबोधविषयत्वाभाववन्तः कथम् आचारात्। अत्र आचारात् इत्यस्य कथनस्य किं तात्पर्यं वर्तते, किमिदम् आचारात् इति। तदा भगवान् भाष्यकारः व्याख्यां विदधाति, आचार्याणाम् उपचारात् न एतेषु आचार्याः अणकार्याणि कृतवन्तः अचकार्याणि कृतवन्तः। तात्पर्यं किमस्ति, आचारात् आचार्याणाम् उपचारात् नाम व्यवहारः, आचारः व्यवहारः। आचार्य व्यवहारः इति कथं कथितः वर्तते अत्र, यतो हि आचार्याः यादृशं मनसि विचारयन्ति तथैव तस्य कार्यस्य विधानमपि तथैव कुर्वन्ति। मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् दुरात्मनां मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् इति कृत्वा ये आचार्याः तेषां मनसि अपि तथैव भवति, वचसि अपि तथैव भवति, कर्मणि अपि तथैव भवति कृत्वा तेषां यः व्यवहारः सः प्रमाणत्वेन गृह्यते। स्माद्धेतोः आचारात् इति कथितं वर्तते। अत्र आचारः कः, आचारः तत्र त्रिषि मृषि कृषे काश्यपस्य इत्यत्र त्रिषि मृषि कृषे मृषि कृषे ककारः ऋलृक् इत्यत्र आगतः, तेन तत्र अच्त्वं वर्तते तद्रीत्या। तेन मृषि घटकः यः षि घटकः इकारः तस्य स्थाने यण् स्यात् यकारः ककारे अचि परे, तेन यकारस्य लोपे त्रिषि मृष्कृषेः इति स्यात्, मृषिकृषेः इति न स्यात्। किन्तु पाठस्तु मृषिकृषेः इत्येव वर्तते। अनेन ज्ञायते यत् अनुबन्धानां प्रत्याहारे ग्रहणं न भवति इति वक्तुं शक्यते, एवं रूपेण समाहितम्। अनन्तरं कथितम् अप्रधानत्वात्। अतः प्रधानत्वात् इति कथनस्य का आवश्यकता, यदा आचारात् इत्यनेन तत्र तथा ज्ञानं जातं पुनः अप्रधानत्वात् इति कथनस्य का आवश्यकता वर्तते। अनेन किञ्चित् तत्र सूच्यते अप्रधानत्वात् इति कथनेन। किं सूच्यते, तात्पर्यम् एवमेव वर्तते यत् सर्वे प्रयोगाः ये साधिताः सन्ति सर्वेषां कृते तथाभूतस्य आचारस्य उपलब्धिः स्यात् न वा इत्यपि कश्चन तत्र विचारः भवेत्। यतो हि ग्रन्थे व्याकरणेन अनेके प्रयोगाः सिद्धाः क्रियन्ते। व्याकरणस्य तादृशं स्वरूपमेव तादृशं वर्तते। तो किं सर्वेषां प्रयोगाणां विषये तथा भूतः आचारः विद्यत वा न वा इति कश्चन विचारः कश्चित् बुद्धौ स्यात्, सोऽपि विचारः अत्र समाहितः स्यात् इति कृत्वा अप्रधानत्वात् इत्युक्तिर्वर्तते वार्तिककारस्य। अप्रधानत्वात् एतस्य व्याख्यानं भगवान् भाष्यकारः विदधाति। न खल्वेषि एतेषाम् अक्षु प्राधान्येन उपदेशः क्रियते। तत्र को तर्हि हलषु कुत एतत् एषा ह्याचार्यस्य शैली लक्ष्यते यत् तुल्यजातीयेषु उपदिशति अचोक्षु हलो हल्स्। अत्र व्याख्यानं भवति भगवता भाष्यकारस्य। न खल्वपि एतेषाम् अक्षु प्राधान्येन उपदेशः। एतेषां हलरूपाणाम् अनुबन्धानाम् अक्षु अच प्रत्याहार बोधक सूत्रेषु। अक्षु अच प्रत्याहारेषु एव नास्ति। अक्षु इति बहुवचनं वर्तते। अच प्रत्याहारक बोधकानि यानि सूत्राणि तेषु इत्यर्थः। अक्षु इत्यस्य तात्पर्यं वर्तते।
अक्षु अच प्रत्याहार बोधक सूत्रेषु अर्थात अयुण रिल नृक ए ओंग अयौचि इति सूत्रेषु प्राधान्येन एतेषां हलामुपदेशः नास्ति। क्व तर्हि एतेषाम् उपदेशः वर्तते? हलषु अर्थात हल बोधक सूत्रेषु अयवर्ट लण इत्यादिषु दशसु सूत्रेषु पूर्वेषु चतुर्षु सूत्रेषु अजबोधकेषु केवलम अचाम उपदेश, हलबोधक सूत्रेषु दशसु केवलम हलाम उपदेश। यत्र यस्य उपदेशः तत्र तस्य प्राधान्यम्। अक्षु अचाम प्राधान्यम, हलाम अप्राधान्यम। हलषु हलाम प्राधान्यम, अचाम अप्राधान्यम वर्तते। अतएव हलादि प्रत्याहार विषये तत्र यः अकारः तस्य उच्चारणाय गृहीतः वर्तते, तस्य हल्त्वेन ग्रहणं तस्य अकारस्य न भवति, अतएव तस्य प्राधान्यात्। एवमेव अचामपि अयम् इत्यत्र यः णकारः, लिट् इत्यत्र ककारः, यङु इत्यत्र ङकारः, इत्यत्र चकारः, तस्य ग्रहणं न भवति। एवम् आचारः भवति तत्र तेषाम् अप्राधान्यत्वात्। अत्र एकः शब्दः अत्र वर्तते, एषा हि आचार्यस्य शैली लक्ष्यते। शैली इति पदस्य कः अर्थः? शैली इति पदस्य अर्थः प्रदीपकारेण कथितः, समाधान पूर्विका प्रवृत्ति ही शैली। समाधान पूर्विका या प्रवृत्ति ही सा शैली लिख्यते। तो शीले भवा शैली इत्युक्तं तत्र शील पदार्थः कः? शील पदार्थ विषये अपि विचारः करणीयः। प्रायः सर्वे कथयन्ति भवतः शीलम् उत्तमं वर्तते, भवान् शीलवान् वर्तते, तर्हि शील पदार्थः कः? अद्य अयं जनः शील पदार्थे किञ्चित् वक्ति। शीलं सद्वृत्तं, शीलम् उच्यते सद्वृत्तं। तत्र शीङ् धातोः शीङ्गो धुक् लक् वलय वालनः इति उणादिसूत्रेण शीङ् धातु अत्र लक् प्रत्यये कृते सति शील शब्दः निष्पद्यते। अथवा तत्र शील धातु एव उपधारणे अर्थे वर्तते, शीलयति उपधारयति सद्गुणान् इति शीलः। एवं रूपेण शील धातोरपि तत्र शील शब्दः संपद्यते। तत्र शील शब्दस्य यत्र प्रयोगः भवति तत्र त्रयोदश गुणाः वर्तन्ते, स एव शीलः इति वक्तुं शक्यते। ब्रह्मण्यता, देवपितृभक्तता, सौम्यता, अपरोपतापिता, अनसूयता, मृदुता, अपारुष्यम, मैत्रता, प्रियवादिता, कृतज्ञता, शरण्यता, कारुण्यता, शांति। तो एते गुणाः यस्य जनस्य हृदि भवन्ति, बुद्धौ भवन्ति, स एव जनः शीलः इति वक्तुं शक्यते, शीलवान् इति वक्तुं शक्यते। शीलम् अस्ति, अस्य असौ शीलः। अत्र अर्षाद्यच् कृते शीलः इति भवति, अथवा मतुः प्रत्यये कृते सति शीलवान् इति भवति। तस्मात् एव शील शब्दात् शीले भवः इति रीत्या तत्र शैली इति रूपं भवति। तस्य अर्थः भवति समाधान पूर्विका प्रवृत्तिः। एवं ही एषा ही आचार्यस्य शैली, समाधान पूर्विका प्रवृत्ति तादृशी वर्तते। स समाधानं कृत्वैव तादृशं प्रयोगं विदधाति आचार्यः। का शैली वर्तते? यत्तुल्य जातीयान् तुल्य जातीयेषु उपदिशति अचोक्षु हलो हल्षु, एतादृशी शैली वर्तते। सः आचार्यः तो तुल्य जातीय, यथा तत्र स्वरत्व जात्यवच्छिन्नाः ये वर्णाः अ इ ऋ लृ ए ओ औ इति वर्तन्ते, तेषाम् एकत्रैव पाठः। व्यञ्जनत्व जात्यवच्छिन्नानाम् एकत्र केवलं हल्षु पाठः वर्तते।
तो श्रत्त जात्यवच्छिन्नानां तत्र अक्षु पाठः एवं व्यंजनत्व जात्यवच्छिन्नानां केवलं हल्षु पाठः। यथा पूर्वं तत्र अक्षु इत्यस्य अजबोधक सूत्रेषु हलसु इत्यस्य हलबोधक सूत्रेषु पाठे एवं रूपेण अतएव तत्र अचोक्षु हलो हलसु इति कथनं वर्तते भगवता भाष्यकारस्य। कैयटोपि तथा कथितवान् तादृशी प्रकृतिः वर्तते। यथा लोके ब्राह्मणैः सह ब्राह्मणा भोज्यन्ते क्षत्रिय से क्षत्रिया भोज्यन्ते एवं तज्जातीयाः तज्जातीय से भोज्यन्ते इति तत्र तथा आचारः दृश्यते। अर्थात सर्वेषां स्वकीय वर्गे एव सर्वे व्यवहाराः विशिष्टाः व्यवहाराः भवन्ति। सामान्य व्यवहाराः तु सर्वैः सह भवन्ति। सामान्याः व्यवहाराः सर्वैः सह भवन्ति, किन्तु ये विशिष्टाः व्यवहाराः तो स्वजातीयैः पुरुषैरेव ये स्वजातीयैः तत्र जनैरेव क्रियते। एवं तत्र तादृशा लोके व्यवहारः दृश्यते। अत्रापि तथैव व्यवहारः यद् भगवान् भाष्य तत्र तत्र आचार्यः नाम अत्र आचार्येति पदेन तत्र भगवतः महेश्वरस्य ग्रहणं यतोहि ते उपदेशकाः सन्ति एतेषां चतुर्दशसूत्राणाम् इति कृत्वा आचार्यपदेन अत्र एवं तत्र दृश्यते। प्रत्याहारान्निके एतस्मिन् द्वितीयान्निके नामके प्रत्याहारान्निके इत्यस्मिन् द्वितीयान्निके तत्र आचार्यपदेन क्वचित् पाणिनेः ग्रहणं भवति, क्वचित् महेश्वरस्यापि ग्रहणं भवति। यथा हि आचार्याणाम् उपचारात् अत्र आचार्यपदेन तत्र पाणिनेः ग्रहणं भवति। नैतेषु आचार्याच् कार्याणि कृतवन्तः इति तेन प्रत्यय अत्रापि आचार्यपदेन तत्र पाणिनेः ग्रहणं वर्तते, किन्तु एषा हि आचार्यस्य शैली लक्ष्यते इत्यत्र आचार्यपदेन भगवतां महेश्वराणां ग्रहणं वर्तते इति तत्र ज्ञातव्यं भवति। अतएव तत्र उद्योतः युद्योतकारः लिखते आचार्य शब्देन अनादि शब्द पुरुषः। अनादि शब्द पुरुषः का महेश्वरः स एव तत्र गृह्यते। यतोहि स एव शब्दस्य पूर्वम् उपदेशं कृतवान् इति कृत्वा अनादि शब्द पुरुषः भगवान् महेश्वरः इत्येव वक्तुं शक्यते। इत्थं तत्र प्रतिपादितम्। अत्रापि किं कश्चन दोषः वा यत्र पुनः लोपश्च बलवत्तरः इति तृतीयः हेतुः अत्र प्रदत्तः। एतस्य किं तात्पर्यम्? एतस्मिन् विषयेपि किञ्चित् विचारणीयमस्ति। तत्र इत्थं भवति यदा अचाम् अक्षु एव पाठः हलां हल्षु पाठः तर्हि ये अनुबन्धाः अत्र अक्षु निर्दिष्टाः तेषां किं प्रयोजनं? तदा उच्यते तत्रैव सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्याम् अपि उक्तं तत्र एतेषां तत्र अनुबन्धानां यत् प्रयोजनं वर्तते तत् प्रत्याहारादि सिद्धि प्रयोजनं वर्तते। यदा प्रत्याहार सिद्धि प्रयोजनं वर्तते तदा एतेषां ग्रहणं कथं न भवति इत्यपि कश्चन विचारः आगच्छति तत्र। तदा उच्यते अजादि प्रत्याहार विषये तत्र एतेषां पारार्थ्यं भवति। केवलम् अजादि प्रत्याहार बोधन एव स्वरूपं भवति, भिन्नं स्वरूपं न भवति इति कृत्वा तेषां ग्रहणं न क्रियते। तथापि तेषां तत्र सत्ता तु स्यादेव। यदा सत्ता वर्तते तर्हि कदाचित् ग्रहणमपि कथञ्चित् भवितुमर्हेत्। यतोहि तेषां निवृत्तिर्तु न भवति तत्र पाठात्। तो निवृत्त्यभावात् तेषां ग्रहणं कथञ्चित् भवितुमर्हेत् इत्यपि काचन संज्ञा काचन जिज्ञासा कस्यचित् स्यात्, कस्यचित् प्रश्नः स्यात्। तस्य किम् उत्तरमिति कृत्वा लोपश्च बलवत्तरः अर्थात् तेषां ग्रहणं कथमपि न स्यात्। अनुबन्धाः ये सन्ति इत्संज्ञकत्वम् अनुबन्धत्वम्
यस्येषाम् इति संज्ञा भवति ये तत्र ते अनुबन्धः कथ्यन्ते। येषाम् इति संज्ञा भवति तेषां लोपः अपि तत्रैव तथैव शीघ्रमेव भवति। अतएव तत्र लोपश्च बलवत्तरः इत्युक्तं वर्तते। लोपः खल्वति तावत् भवति, अर्थात् यथा अच् प्रत्याहाराणां ग्रहणं प्रवर्तते तो तत्र अच् प्रत्याहार साधन समये तत्र अच्त्वेन वर्णसमाम्नाय घटिताः वर्णाः न गृह्यन्ते, अपितु तत्सदृशाः गृह्यन्ते। यतोहि प्रत्युच्चारणे शब्दो भिद्यते इति रीत्या वर्णसमाम्नाय पठिताः ये वर्णाः सन्ति तेषां तत्तत् प्रत्याहारत्वेन ग्रहणं कथं भवितुमर्हति, किन्तु तत्सदृशानां ग्रहणं भवितुमर्हति इति कृत्वा तत्सदृशानामेव ग्रहणं भवति। अतएव तत्र नागेशेन आदिरन्तेन सहेता इति सूत्रस्य अर्थः एव कश्चन भिन्नः विहितः। अन्त्येन इता तत्सदृशेन आदिः तत्सदृशः ताभ्याम् आद्यन्ताभ्याम् अवयवाभ्याम् अवयविः आ इ उ ऋ ए ओ ऐ औ एतेषां वर्णानां सदृशानां वर्णानां संज्ञकः अच् इति भवति। इति कृत्वा अच् इत्यनेन अयुङ् ऋलृक् ए ओङ् अयौचि इत्यत्र पठिताः उपदिष्टाः ये वर्णाः सन्ति तत्सदृशाः ये वर्णाः तेषां तत्र अच्त्वेन ग्रहणं भवति, सादृश्यं तद्रूपत्वेनैव। अतएव तो आ इ उ ऋ ए औ एतेषामेव अच्त्वेन ग्रहणं भवति। यतोहि तत्र तेषां तथा ग्रहणं भवितुमर्हति, यतोहि प्रत्युच्चारणे शब्दो भिद्यते इति रीत्या। अयुण् ऋलृक् एवं अयौच् इति पठिताः ये वर्णाः सन्ति ते तत्रत्याः एव, किन्तु तेषां तत्सदृशानां तथा ग्रहणं भवति इति कृत्वा तत्र सादृश्ये लक्षणात्र क्रियते। अन्त्येति पदस्य आदिति पदस्य समुदायघटकानामपि तत्सदृशानां ग्रहणं भवति इति वक्तुं शक्यते। अतएव अत्रापि प्रतिपादयति तत्र उद्योतकार एवं च पूर्वानुबन्धलोपात् आदिरान्तेन इति संज्ञा विधान काले असन्निहितानाम् अन्वयः एवं च अनुबन्ध सदृश भिन्नानामेव मध्यक सदृशानां ग्राह्यतां बोधयन्। मध्यक सदृशानाम् इति उक्तं वर्तते। अनुबन्ध सदृश भिन्नानामेव मध्यक सदृशानां ग्राह्यतां बोधयन्ति इति कथयन्ति। अनेन ज्ञायते तत्र यतोहि नागेशभट्टः तत्र सतर्कं प्रतिपादनं विदधाति, एवं नास्ति प्रदीपकारोऽपि तथैव विदधाति। क्वचित् अनयोः मतभेदोऽपि भवति। यस्य विचारः अनेन जनेन तत्र महाभाष्य तत्त्वविमर्शः इति ग्रन्थे कृतवान्, यस्य प्रकाशनमपि जातं वर्तते। तत्र विशिष्टजिज्ञासुभिः तत्रैव द्रष्टव्यं यत् कथं भूतः विचारः प्रदीपोद्योतयोः मतभेदविषये भवति। कस्य मतं ज्यायः वर्तते, कस्य मतं तत्र ज्यायः नास्ति। एतः एवं भूतः कश्चन विचारः अनेन जनेन विहितः तत्र। तो लोपश्च बलवत्तरः इति विषये अत्र प्रतिपादितं भवति। आदिरन्तेन सहेता इति सूत्रेण यः तत्र प्रत्याहारः साध्यते तत्र अयुणादि घटक वर्णानामेव तत्र अजादि संज्ञा न भवति, अपितु तत्र सदृशानामेव वर्णानां तत्र भवति इति प्रतिपाद्यते। एवं च अनुबन्ध सदृश भिन्नानामेव मध्यक सदृशानां ग्राह्यतां बोधयति एवं रूपेण नागेशभट्टः। एवं तत्र अतएव तत्र घटकानां लोपः न भवति, किन्तु अयुण् ऋलृग् एतेषां यदा प्रत्याहारस्य ग्रहणं भवति तदा तत्र उच्चारणसमये तु ते भवन्ति अनुबन्धः। यतो उच्चारणमेव न स्यात् तर्हि अनुबन्धत्वं इति संज्ञा विधानं कथं स्यात् इति कृत्वा
ऐ उण् ऋल्दृक् ए ओङ् ऐ औच् इति उच्चारण समये तेषाम् अनुबन्धानां स्थितिः भवति, किन्तु ग्रहण समये ते अनुबन्धः क्रियते, यतोहि लोपश्च बलवत्रः तेषां तत्र तस्य लोपः इति सूत्रेण लोपः भवति। लोपश्च बलवत्रः इत्यस्य किं तात्पर्यं? तस्य लोपः इति लोपशास्त्रीय उद्देश्यतावच्छेदकाक्रान्तत्वात् इति तत्र तस्य उद्देश्यं भवन्ति, उद्देश्यसत्त्वात् तत्र तस्य लोपः जायते इति लोपश्च बलवत्रः, अतएव तेषां ग्रहणं भवति। एवं रूपेण समाहितं, यद्यपि यत्रापि तत्र भूयान् विचारः वर्तते, किन्तु सः विचारः तुल्यास्य प्रयत्नम् इति सूत्रविषये यदा तत्र लपरत्वं वक्ष्यामि, एवं रूपेण भाष्यं वर्तते, तत्र विषये भूयान् विचारः भविष्यति। तत्र र प्रत्याहारस्य ग्रहणं कर्तुं शक्यते, न वा कर्तुं शक्यते। अत्र यद्यपि भगवता तत्र नागेशभट्टस्य भूयान् विचारः भवति, सः तत्र र प्रत्याहारं नैव स्वीकरोति, किन्तु अन्ये तत्र ये विचारकाः वर्तन्ते आचार्याः, ते र प्रत्याहारं स्वीकुर्वन्ति। एतस्मिन् विषये र प्रत्याहार विषये लपरत्वं वक्ष्यामि इति विषये च तत्र तुल्यास्य प्रतिसूत्रव्याख्यानविषये तत्र वयं विचारं करिष्यामः। अधुना तु तत्र केवलं सामान्येन विचार्यते। अग्रे तत्र यद्यपि एतत् समाधानं जातम्, एतैः त्रिभिः हेतुभिः यत् अनुबन्धानां तत्र अष्ट्वेन ग्रहणं न भवति, तत्र भिन्नानां हल्त्वेन तेषां ग्रहणं भवति, हल प्रत्याहारत्वेन। अत्रापि कथं न ग्रहणं भवति इत्यपि विषये किञ्चित् भिन्नतया भगवान् भाष्यकारः विचारयति। उकालो जिति वा योगस्तत्कालानां यथा वेत अचां ग्रहणमच कार्यं तेनैषां न भविष्यति। यतोहि एवं भूतः कोऽपि अच नास्ति, या ह्रस्वो वा दीर्घो वा प्लुतो वा न भवेत्। सर्वे अचः ह्रस्व दीर्घ प्लुत धर्मवन्तः भवन्ति। तर्हि अत्र ह्रस्व दीर्घ प्लुत विधानं केन सूत्रेण भवति? तद्भवति उकालो झ्रस्व दीर्घ प्लुतः इति सूत्रेण। तो उकालो झ्रस्व प्लुतः इत्यत्र योग दीर्घ प्लुतः इति सूत्रे योगद्वयं स्वीक्रियते। उकालो इति वा योगः, तदनन्तरं ह्रस्व दीर्घ प्लुतः तत्कालानां यथा तत्कालानां एकमात्रिक उकार द्विमात्रिक उकार त्रिमात्रिक उकाराणां येन तत्र ह्रस्व दीर्घ प्लुत संज्ञा कार्यं यथा भवेत्, अचाम ग्रहणम अच कार्यम् एवं भूतम अचाम ग्रहणम अच कार्यार्थं वर्तते। तेन येषां नाम अनुबन्धानां तत्र ग्रहणं न भविष्यति इति तथा विचारितं वर्तते। अतएव भगवान् भाष्यकारः तथैव तत्र व्याख्यात्यपि अथवा योग विभागः करिष्यते। उकालोच उ इत्येवं कालो अच भवति, अर्थात यह कश्चन अपि अच, यह एकमात्रिका यह उकारः, द्विमात्रिका विकारः, त्रिमात्रिका यह ऊकारः, ते एवं भूताः ये एकमात्रिकाः द्विमात्रिकाः त्रिमात्रिकाः अचः वर्तन्ते, ये तत्र ये सन्ति अच इति न तत्र केवलमेव एकमात्रिकाः द्विमात्रिकाः त्रिमात्रिकाः ये वर्णाः सन्ति तेषां ते अच भवति, या एवं भूताः कालः अच भवति नाम तेषां ते अच इत्पदेन तेषां ग्रहणं भवति। ततः ह्रस्व दीर्घ प्लुतश्च अर्थात तेषामेव एकमात्रिकानाम् अचां ह्रस्व इति संज्ञा, द्विमात्रिकानां दीर्घ इति संज्ञा, त्रिमात्रिकानां प्लुत इति संज्ञा।
अत्र एकः प्रश्नः भवति, किम् ऊकालोच इति यत् वर्तते, किम् एकमात्रिकानां द्विमात्रिकानां त्रिमात्रिकानां तत्र अच संज्ञां विदधाति वा? यतोहि अत्र एवमेव तत्र पंक्त्या तथैव प्रतीयते, ऊकालो अच उ उ उ इत्येवं कालः अच भवति। अनेन किं ज्ञायते? उ उ उ इत्येवं कालः अच भवति न अच संज्ञकः भवति। एवं नास्ति। एतस्य तात्पर्यं वर्तते चेत् एतेषाम् असंज्ञा भवति इत्युच्यते, तर्हि असंज्ञा विधायकं सूत्रं तु आदिरन्तेन सहेत इति सूत्रं वर्तते, न अनेन असंज्ञा विधीयते, तर्हि अच भवति इत्यस्य किं तात्पर्यम्? अच भवति इत्यस्य तात्पर्यं भवति एकमात्रिकत्वं द्विमात्रिकत्वं त्रिमात्रिकत्वं केवलम् अक्षुरेव भवति, अन्यत्र न भवति। एवं रूपेण एते अच धर्माः वर्तन्ते। एकमात्रिकत्वं द्विमात्रिकत्वं त्रिमात्रिकत्वं एते धर्माः कस्य सन्ति? अचः सन्ति। अतएव इत्येवं कालः अच भवति, अर्थात् तेषाम् अचः धर्माः एते वर्तन्ते इति कृत्वा तेषामेव ह्रस्व दीर्घ पुल्लिङ्गसंज्ञा भवति इति तत्र एवं बहुतः कश्चन विचारः। तदा तत्र उच्यते एवमपि कुक्कुटः इत्यत्र प्राप्नोति। कुक्कुटः इत्यत्र ककारद्वयस्य स्वरूपं वर्तते। ककारद्वयस्य एकत्वादेव, यथा अकारः एकः तथैव ककारः एकः। तो ककारद्वयस्यापि सत्त्वात् तत्रापि एकत्वमेव तिष्ठति, अर्थात् एक वर्णत्वमेव आगच्छति। वर्णद्वयत्वं नागच्छति, वर्णद्वयं न भवति तत्र कूट इत्यत्र ककारद्वयं यद् वर्तते। तो एक वर्णत्वात् अत्रापि व्यञ्जनं चार्धिमातिक्रम इति कृत्वा वर्णद्वय संयोगात् अत्र एकमात्रिकत्वं तिष्ठति। तो अस्यापि तत्र अज विशिष्टं यत् कार्यं या निमित्तकं यत् कार्यं तत् स्यात्। तत्र किं स्यात्? कुक्कुटः इत्यत्र ककारे अचि परे अत्र उकारस्य यणकार्यं स्यात् अत्र कुक्कुटः इत्यत्र। एवं कश्चन दोषः उपस्थापितः। अस्य दोषस्य परिहारं विदधाति भगवान् भाष्यकारः, तस्मात् पूर्वोक्त एव परिहारः। इयं पंक्तिः तत्र संदिग्धा वर्तते। कथं संदिग्धा वर्तते? तस्मात् पूर्वोक्त एव परिहार इति कृत्वा अनुबन्धानां तत्र अधिग्रहणेषु ग्रहणं न भवति इति विषये आचारादप्रधानत्वात् लोपश्च बलवत्तरः इति यत् समाधानं यः परिहारः वर्तते स एव पूर्वोक्तः परिहारः उचितः इति कश्चन अर्थः प्रतीयते। किन्तु अयम् एतस्य परिहारः नास्ति। एतस्याः पङ्क्तेः इदं तात्पर्यं नास्ति। तर्हि किं तात्पर्यं वर्तते? तत्र एतस्य परिहारः तत्र एङ्गो अयौच् इति सूत्रेभितः सपरिहारः पूर्वोक्तः परिहारः अत्र स्वीकरणीयः। कथं? तत्र मात्रिकं व्यञ्जनं न भवति। एतादृशं परिहारः तत्र दत्तः वर्तते। एतादृशं व्यञ्जनं चार्थमात्रिकं यद् भवान् अत्र कथयति यत्र ककारद्वये तत्र एकस्यैव ककारस्य तत्र सत्त्वात् मात्रिकत्वं तिष्ठति एवं न। प्रत्युच्चारणे शब्दो भिद्यते इति रीत्या अत्र ककारद्वयं तत्र भिन्नं भिन्नमेव स्वरूपं तयोर्वर्तते। प्रथमः ककारः पृथक्, द्वितीयः ककारः पृथक्। उभयोः पृथक्त्वात् अर्धमात्रिकत्वमेव प्रत्येकं तिष्ठति इति कृत्वा मात्रिकत्वमेव नास्ति। तो मात्रिकत्वाभावात् तेषां तत्र ह्रस्वदीर्घादि संज्ञाः न स्युः इति कृत्वा तस्य ग्रहणं न भवितुमर्हति। अतएव तत्र न कश्चन दोषः। तस्मात् पूर्वोक्त परिहारः इत्यस्य एतदेव तात्पर्यम्। अतएव प्रदीपकारः अपि तथैव समादधाति। अत्र च यद्यपि अयं परिहारो सिद्धौ एतौ ककारौ न च वर्णद्वयेन एका जातिर्व्यज्यते तथापि पूर्वमेव मात्राकालः अच गृह्यते न च मात्रिकं व्यञ्जनमस्ति इत्युक्तत्वात् पुनरिह नोक्तः। एतत् तात्पर्यं। यद्यपि अत्र
वर्णद्वय एकः एव जाति भिन्ना भिन्ना जातिर्नास्ति तो जातित्वात् तत्र तु एकत्वम् आगच्छति तेन तथा दोषः भवितुमर्हति किन्तु अत्र तथापि पूर्वमे मात्रा कालः अच गम्यते मात्रा कालः अत्र गम्यते मात्रा तथा दोषः स्यात् किन्तु न च मात्रिकं व्यञ्जनमस्ति इति तथा समाधानं भगवता भाष्यकारेण पूर्वम् एवं सूत्र विषये भाष्य व्याख्यान समये तत्र कृतं वर्तते तेन तादृशः पूर्वोक्तः यः परिहारः स एव परिहारात्रापि ग्रहणीयः अर्थात एवं भूतं यत् विचारः उकालोजिति योगो योगस्तत्कालानां यथा भवेत् अचां ग्रहणमच कार्यं तेनैषां न भविष्यति अनेनापि अनुबन्धानां ग्रहणाभावस्य सिद्धता जायते एव अपि च एष एवार्थ अति भाष्यकारेण कथितम् अतएव तत्र इदमपि समाधानं शोभनम् अतएवार्थ इति कथनस्य तात्पर्यं वर्तते अपर अर्थात् अपरमपि किञ्चित् समाधानं वदति भगवान् भाष्यकारः ह्रस्वादीनां वचनात् प्राग्यावत् तावदेव योगोस्तु अच कार्याणि यथासु तत्काले श्वक्षु कार्याणि तो ह्रस्वादीनां वचनात् ह्रस्व दीर्घ प्लुत इति वचनात् तत्र प्राग्यावत् तावदेव योगोस्तु अर्थात तेषाम् एकमात्रिकाः द्विमात्रिकाः त्रिमात्रिकाः ये वर्णाः सन्ति तो प्राग यावत् अर्थात प्राग अर्थात उ इति येषां यस्वरूपं वर्तते तावत् कालकाः ये अचः सन्ति तेषामेव तादृशः योगः अर्थात ह्रस्व दीर्घ प्लुत विधान योगः भवति तेषु एव अच कार्याणि भवन्ति तत्कालेषु अक्षु कार्याणि भवन्ति अच कार्याणि ते तत्कालेषु अक्षु तत्कालेषु अर्थात एकमात्रिक द्विमात्रिक त्रिमात्रकेषु अक्षु एव तानि कार्याणि अच कार्याणि भवन्तु एतदर्थम् एतेषाम् अनुबन्धानां ग्रहणं तत्र अक्षु न भवति एवं रूपेण अत्र तृतीयं समाधानं भगवता भाष्यकारेण दत्तम् अतएव अनुबन्धानां ग्रहणं न भवति तत्र प्रत्याहारेषु यद्यपि यत्र यथा तत्र पूर्व उपात्तं प्रत्याहार विबन्धानां कथम् अज ग्रहणेषु न अत्र अज प्रत्याहार विशेष शंका कृता वर्तते तेन तु हलादि प्रत्याहारेषु तेषां ग्रहणं कथञ्चित् स्यात् इत्यपि काचन जिज्ञासा भवितुमर्हति एतस्य समाधानम् एतदेव तत्र वक्तुं शक्यते यत् प्रत्याहारेणुबन्धानां कथम् अग्रहणौ इत्यत्र अचिति पदेन प्रत्याहारमात्रस्य ग्रहणं भवति तेन प्रत्याहारमात्रस्य ग्रहणस्य सत्त्वात् अर्थात् अच् पदम् अत्र उपलक्षकं वर्तते सर्वेषां प्रत्याहाराणां सौबोधकत्वं स्वेतरबोधकत्वम् इति उपलक्षणस्य अर्थः वर्तते तया रीत्या अत्र सर्वेषु प्रत्याहारेषु अनुबन्धानां न ग्रहणं भवति इति सिद्ध्यति एतस्मिन् विषये भूयान् विचारः वर्तते अपि च अत्र एतत् सर्वमादायैव एतद्वाक्यं वैयाकरण निकाय प्रसिद्धं वर्तते प्रत्याहारेषु अनुबन्धानां ग्रहणं न भवति अतएव न कि कस्मिंश्चित् प्रत्याहारे अनुबन्धाः गृह्यन्ते इति सम्यक्तया भगवता भाष्यकारेण विचारितम् यतो हि समयः सञ्जातः अतः अत्रैव सर्वान् विदुषः प्रणम्य विरम्यते जयति संस्कृतं जयति भारतम्।